यथा समुद्रे जलपदे विसंग्रामे संगातुरं मा जादल शिवातनोः शिवा विस्वाहा भेकजी शिवारुदभेकजी तया नो मृडजी वशे पर्णो रुदशहेतु व्रणदुपरते खजदुर्मतिरघायोः आवधिरामावदनिर्दोकाय तनयाय मृडो मेषुटम शिवतम शिवो नः शुमना भव परमे विजयसन्धाय कृतिं वचान आजर्पिनाकमृदागहि विकृतविलोहित नमस्ते अस्तु भगवः चास्ते सहस्रमो हेतयो नमस्वन्विवन्ताः सहस्राणि सहस्रो बाहुस्तव हेतयः ताशामीशानो भगवः पराचीनामुखाकृते असंख्याता सहस्राणि चेरुद्रा अधिभूम्यां मा देखापुसात्रयोजने वधनवान् तनमसि अस्मिन् महत्तरलवेन्तरिचे भवा अधि तेघापुसात्रयोजने वधनवान् तनमसि नीलग्रीवाः श्रीकण्ठादिभगुन्द्रापशुताः तेघापुसात्रयोजने वधनवान् तनमसि नीलग्रीवाः श्रीकण्ठाः सर्वाधः चमाचराः तेघापुसात्रयोजने वधनवान् तनमसि चेवचेवसक्विञ्जरा नीलग्रीवा विलोहिताः तेघापुसात्रयोजने वधनवान् तनमसि चेभूतानामधिपतयो श्रियासः कपर्दिनः तेघापुसात्रयोजने वधनवान् तनमसि जे पदापदे वृथा आजुषः तेघापुसात्रयोजने वधनवान् तनमसि चेन्निर्धान् विषदन् श्रिगाहस्ता निगङ्गिणः तेघापुसात्रयोजने वधनवान् तनमसि ओचेन्निवदन्पात्रे कुरुतो जनान्ना तेघापुसात्रयोजने वधनवान् तनमसि जहेतावन्तशभूयागुदोद्राप्रस्थिरे तेघापुसात्रयोजने वधनवान् तनमसि नमो दिव्येभ्यो चेदिविजयकाम्बरगविगवः तेभ्यो दशप्राचुरदशचिणादशप्रतिचुरदशोदिचुरदशोर्ध्वाः तेभ्यो नमो हृदयनो वन्दतेनो मृडयन्तु ते चन्दिकिमोजसनो द्वेषतमे काञ्जम्बे ददमः नमो दिव्यो जय पृथिव्यां जेखामन्नमिगवः तेभ्यो दशप्राचुरदशचिणादशप्रतिचुरदशोदिचुरदशोर्ध्वाः तेभ्यो नमो हृदयनो वन्दतेनो मृडयन्तु ते चन्दिको यशनो द्वेषतमे काञ्जम्बे ददमः नमो दिव्यो जय पृथिव्यां जेखामन्नमिगवः तेभ्यो दशप्राचुरदशचिणादशप्रतिचुरदशोदिचुरदशोर्ध्वाः तेभ्यो नमो हृदयनो वन्दतेनो मृडयन्तु ते चन्दिको यशनो द्वेषतमे काञ्जम्बे ददमः ॐ भूः ॐ भुवः ॐ स्वः ओं वयं सोमवर्ते तौमनुर्धा प्रजावन्तः सचेमहि एव दुर्भागः सहस्राम्बिकयातन स्वाहैकते दुर्भाग आपुते पशो अवृतमधिवह्यवदेवं त्र्यम्बकं वा यथा हृदान विशाय तो भेकजमत भेकजङ्गमे स्वाय दुर्गाय भेकजं मा दुहं मेघाय मेकै त्र्यम्बकं यजामहे सुगन्धिं विवर्धनं मा उर्वारुकमिव वन्दनान् मृतोर्मुचीयमामृतातो त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमुचीयमामुदः एतदे रुद्रावशन्तेन परो मोजुधन्वापिना कावशः प्रतिवाशः ऐगुंसन्नः शिवोतिः द्रायुगं जमदगनेः कहिद्रायुगं जद्देवे रुद्रायुगं तन्नो रुद्रायुगं मा शिवो नामायुधे विदानमस्ते असुमामाहि पुंशीः निवर्तयाम्यायुगेन्नाद्याय प्रजानाय स्वोकावजीज्याय ॐ मा व्रज भीमजुधाञ्जधनुषो शाञ्चवाञ्चाभिगवाच विचिपः स्वाहा अग्निकुं हृदयेनासनिकुं हृदयाग्रेण पशुपतिं कृतहृदयेन भवञ्जकनाथर्वदशाभ्यामीशानम् मन्युना महादेवन्तः पृथुकेनो क्रन्देव वृणाशुजनो शङ्कीनिकोशाभ्यां मा उरल्लोहितेन मृतमो सौवृतेन तन्दो वृतेनेन्द्रं प्रकीटेन मरुतो बलेन शात्यन् प्रमुदा भविष्यकण्डकं शान्तः पार्श्वं महादेव जगत्समनुः पशुपतेः पुरी तथा लोमव्यः स्वाहा तुजे स्वाहा लोहिताय स्वाहा मेधोभ्यः स्वाहा माकुशेभ्यः स्वाहा अश्नाभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेदशो स्वाहा वायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा प्रियासाय स्वाहा सुजे स्वाहा सोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तपमानाय स्वाहा तपदाय स्वाहा कर्माय स्वाहा निष्कृते स्वाहा प्राजते स्वाहा भेकजाय स्वाहा जमाय स्वाहा अंतकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मत्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्यावा पृथिव्याः स्वाहा ओम मावाजशमे प्रणवशमे प्रयतिशमे प्रहृतिशमे धेतिशमे क्रतुशमे स्वरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिशमे स्वशमे जतेन कल्वान्तां मा प्राणचमे पानचमे व्यानचमे सुचमे चितञ्चम आधीतञ्चमे वाक्यमे मनचमे चक्षुचमे श्रोत्रञ्चमे दशचमे बलञ्चमे जतेन कल्वान्तां मा ओजचमे सहचमात्मा चमे तनुश्चमे शर्मचमे भर्मचमे गानिचमे स्थितिचमे परोमुखिचमे शरीराणिचम आयुषमे जराचमे ततेन कल्वान्तां मा चैचञ्चम आधिपत्यञ्चमे मन्नुचमे भामुचमे मचमे भचमे चेमाचमे महिमाचमे वरिमाचमे प्रतिमाचमे
वरिहिमा च मे द्राघिमा च मे वृद्धं च मे वृद्ध च मे च तेन कल्वन्तां मा शत्यं च मे श्रद्धा च मे जग च मे धनं च मे विश्वं च मे महा च मे क्रीडा च मे मोद च मे चादं च मे जनिगमाणं च मे सुखं च मे सुकृतं च मे च तेन कल्वन्तां मा हृदं च मे मृदं च मे चमं च मे नामयं च मे जीवाद च मे दीर्घायुधं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखां च मे सुदिनं च मे च तेन कल्वन्तां मा संता जनता च मे चंदा च मे क्षेम च मे दिति च मे विश्वं च मे महा च मे संविश्च मे ज्ञात्रं च मे सु च मे प्रसु च मे शीलं च मे लय च मे च तेन कल्वन्तां मा संच मे मय च मे प्रियं च मे नुकाम च मे काम च मे सौमन च मे भग च मे द्रविणं च मे भद्रं च मे श्रेय च मे वसीय च मे रस च मे च तेन कल्वन्तां मा उर्ज च मे श्रोणिता च मे पय च मे रस च मे घृतं च मे मधु च मे शति च मे शपीति च मे कृडि च मे वृडि च मे जैत्रं च मे औद्विद्यं च मे तेन कल्वन्तां मा रयि च मे राय च मे पुषं च मे पुट च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे पुयवं च मे चितं च मे नं च मे च मे च तेन कल्वन्तां मा वितं च मे वेद्यं च मे भूतं च मे भविक च मे सुगं च मे शुभदियं च मर्धं च मर्धि च मे कृतं च मे कृति च मे मधि च मे सुमधि च मे च तेन कल्वन्तां मा प्रीहय च मे जवा च मे माका च मे तिला च मे मधुगा च मे कल्वा च मे प्रियंगव च मे डव च मे श्यामाका च मे नीवारा च मे गोधूमा च मे मसूरा च मे च तेन कल्वन्तां मा अस्मा च मे मृतिका च मे गिरे च मे पर्वता च मे सिगता च मे वनपद च मे हिरण्यं च मे यज मे श्यामं च मे लोहं च मे शीसं च मे त्रपु च मे च तेन कल्वन्तां मा अग्नि च मे इन्द्र च मे सोम च इन्द्र च मे अग्नि च मे इन्द्र च मे सोम च इन्द्र च मे सविता च मे इन्द्र च मे सरस्वती च मे इन्द्र च मे पूर्वा च मे इन्द्र च मे बृहस्पति च मे इन्द्र च मे च तेन कल्वन्तां मा मित्र च मे इन्द्र च मे वरुण च मे इन्द्र च मे धाता च मे इन्द्र च मे कषा च मे इन्द्र च मे मरुद च मे इन्द्र च मे मरुद च मे इन्द्र च मे विश्वे च मे देवा इन्द्र च मे च तेन कल्वन्तां मा पृथ्वी च मे इन्द्र च मे तरिजं च मे इन्द्र च मे द्यौ च मे इन्द्र च मे समा च मे इन्द्र च मे नक्षत्राणि च मे इन्द्र च मे दिश च मे इन्द्र च मे च तेन कल्वन्तां मा अग्गुंसु च मे रसु च मे दाभ्य च मे धिपति च मे उभागुषु च मे तर्जाव च मे इन्द्रवायव च मे मैत्रा वरुण च मे आसुन च मे प्रतिपस्थान च मे सुख च मे मन्दी च मे तेन कल्वन्तां मा आग्रेण च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च मे इन्द्राग्न च मे ऐन्द्राग्न च मे महावैश्वदेव च मे ध्रुव च मे वैश्वानर च मे इन्द्राग्न च मे महावैश्वदेव च मे मरुदतीया च मे निष्कैवल्य च मे शारद च मे शारद च मे पार्थिवत च मे हारियोजन च मे च तेन कल्वन्तां मा जुध च मे चमसा च मे वाजव्यान च मे द्रोणकलश च मे ग्रावाण च मे दिगवडे च मे भूतप्रदातपनीय च मे वेद च मे परहि च मे विवृत च मे सदाकार च मे च तेन कल्वन्तां मा जुध च मे चमसा च मे वाजव्यान च मे द्रोणकलश च मे ग्रावाण च मे दिगवडे च मे भूतप्रदातपनीय च मे वेद च मे परहि च मे विवृत च मे सदाकार च मे तेन कल्वन्तां मा जुध च मे चमसा च मे वायव्यान च मे द्रोणकलश च मे ग्रावाण च मे दिगवणे च मे भूतप्रदातपनीय च मे वेद च मे परहि च मे वृद्ध च मे सदाकार च मे तेन कल्वन्तां मा जुध च मे चमसा च मे वायव्यान च मे द्रोणकलश च मे ग्रावाण च मे दिगवणे च मे भूतप्रदातपनीय च मे वेद च मे परहि च मे सदाकार च मे तेन कल्वन्तां मा अग्नि च मे घर्म च मे कश मे सूर्य च मे प्राण च मे स्वमेध च मे पृथ्वी च मे दितिश्च मे द्यौ च मे मूलयः सकवरयोदश च मे तेन कल्वन्तां मा व्रतं च तपस मे तपस मे संवत्सर च मे होरात्रे उर्वशी मे व्रतधन्तरे च मे तेन कल्वन्तां मा एका च मे त्रिश च मे पञ्च च मे शत च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे शतदश च मे शतदश च मे नवदश च मे एकविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे शतविंशति च मे नवविंशति च मे एकत्रिंशति च मे स च मे तेन कल्वन्तां मा जुध च मे टौ च मे द्वादश च मे षोडश च मे विंशति च मे चतुर्विंशति च मे षड्विंशति च मे द्वाविंशति च मे द्वात्रिंशति च मे खट्त्रिंशति च मे खट्त्रिंशति च मे चत्वारिंशति च मे चतुर्वारिंशति च मे अष्टाचत्वारिंशति च मे तेन कल्वन्तां मा त्रविश मे त्रवी च मे त्रिवाट् च मे द्यौहि च मे पञ्चाविश मे पञ्चावी च मे त्रिवश च मे त्रिवसा च मे त्रिजवाट् च मे त्रिजौहि च मे तेन कल्वन्तां मा पटवाट् च मे पटौहि च मौजा च मे वसा च मे ऋगव च मे वेह च मे नटवान् च मे
हे जुमे जुनेन कल्पन्ताम् पाजाय स्वाहा प्रणवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनकुंशिनाय स्वाहा विनकुंशिनान्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनसपतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राजराजयन्ता श्रीमन ऊर्जयिषा प्रणीत्वा प्रजानान्त्वाधिपतियाय आयुर्देन कल्पदां प्राणो जतेन कल्पदां युर्देन कल्पदां श्रोत्रां जतेन कल्पदां वाक्जतेन कल्पदां मनोजतेन कल्पदां आत्माजतेन कल्पदां ब्रह्माजतेन कल्पदां ज्योतिर्जतेन कल्पदां उदकेन कल्पदां प्रज्ञाजतेन कल्पदां जत्नौ जतेन कल्पदां महतोजतां जबृहदधन्तरं च सदेवा अगनमामृत अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा ओम ऋजं वाजं प्रपदने मनोजजुः प्रपदने शाम प्राणं प्रपदने जजुः श्रोत्रं प्रपदने वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं च चुकोर्मनसो वात्रीणं बृहस्पतिर्मे तदथा सुसन्नो भवद्वति भूर्भुवः स्वः ओम गयानजरा भुवदूति सदावृतः सखा कया सतिशया वृता कत्वा सद्यो मदानामघोषो मदसन्दतः तृणाचितावजेव सुअभिगुणः सखैनामविता चरित्रीणां मा शतं भवासुयुद्वे गया त्वन्न उदा प्रबन्धसे मृगन्नाम् अयासो दिव्यापरो इन्द्रो विदुराजते शन्नो अधिपते शाञ्चतुपते शन्नो मित्रः शं वरुणः